सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द गोपियर्गळ पाराट् ब्रजेश्वरशौरि वचो निशम्य ब्रजेश्वरशौरि वचो निशम्य ब्रजेश्वरशौरि वचो निशम्य समाव्रजन्नध्वनिपीतचेताः समाव्रजन्नध्वनिभीतचेताः समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य निष्पिष्टनिःशेषतरुं निरीक्ष्य निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वां कञ्चित् पदार्थं शरणं गतस्त्वां कञ्चित् पदार्थं शरणं गतस्त्वां निशम्य गोपी वचनादुदन्तं निशम्य गोपी वचनादुदन्तं निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्ताः सर्वेऽपि गोपा भयविस्मयान्धाः सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पादितं घोरपिशाचदेहं त्वत्पातितं घोरपिशाचदेहं त्वत्पातितं घोरपिशाचदेहं देहुर्विधूरेत देहुर्विदूरेथ देहुर्विदूरेथ कुठारकृतं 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 त्वत्पीतपूतस्तनधच्छरीरात् त्वत्पीतपूतस्तनतच्छरीरात् त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्छतरो हि धूमः समुच्चलन्नुच्चतरो हि धूमः समुच्चलन्नुच्चतरो हि धूमः शङ्खामधाथा गरवकिमेषः शङ्कामधादा गरवकिमेषः शङ्कामधादा गरवकिमेषः किं चान्तनो गौ कुलबोधवेति किं चान्दनो गौ गुलबोधवेति किं चान्दनो गौ गुलबोधवेति मतङ्गसङ्घस्य फलन्नदूरे मदङ्गसङ्गस्य फलन्नदूरे मदङ्गसङ्गस्य फलन्नदूरे क्षणेन तावत् भवतामपि स्यात् क्षणेन तावद् भवतामपि स्यात् क्षणेन तावद् भवतामपि स्यात् इत्युल्लभन्वल्ल इत्युल्लपन्वल्ल इत्युल्लपन्वल्ल वथल्लजेभ्यः वतल्लजेभ्यः वतल्लजेभ्यः त्वं पूतनाम् अतनुता सुगन्धिम् अतनुता सुगन्धिम् त्वं भूतनामादनुधा सुगन्धिम् त्वं पूतनामातनुता सुगन्धिं त्वं पूतनामातनुथा सुगन्धिं चित्रं पिशाच नहदः कुमारः चित्रं पिशाच्या नहतः कुमारः चित्रं पिशाच्या नहतः कुमारः चित्रं पुरैव हतिशौरिनेथम्
चित्रं पुरैवा कथिशौरिनेदं चित्रं पुरैवा कथिशौरिनेदम् इति प्रशंसन् किल गोपलोको इति प्रशंसन् किल गोपलोको इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत् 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 दिने दिनेध प्रतिवृत्तलक्ष्मीः दिने दिनेथ प्रतिवृद्धलक्ष्मीः दिने दिनेथ प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्य शतो व्रजोऽयम् अक्षीणमाङ्गल्य शतो व्रजोऽयम् अक्षीणमाङ्गल्य शतो व्रजोऽयम् भवन्निवासाधैवासुदेव भवन्निवासा दैवासुदेव भवन्निवासा दैवासुदेव प्रमोदसान्त्रपरितो विरेजे प्रमोदसान्द्रपरितो विरेजे प्रमोदसान्द्रपरितो विरेजे गृहेषु ते कोमलरूपहासम् गृहेषु ते कोमलरूपहासं गृहेषु ते कोमलरूपहासम् इतः कथा सङ्कुलिताकमन्यः इतः कथा सङ्कुलिताकमन्यः इतः कथा सङ्कुलिताकमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा वृत्तेषु कृत्येषु भवन्निरीक्षा वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्तन् समागता प्रत्यहमत्यनन्दन् समागता प्रत्यहमत्यनन्दन् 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 अहो कुमारो मयि दत्तदृष्टिः अहो कुमारो मयि दत्तदृष्टिः अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन स्मितं कृतं मां प्रतिवत्सकेन स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्यपाणिम् एह्येहि मामित्युपसार्य पाणी एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः त्वयीश किं न कृतं वधूभिः त्वयीश किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन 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 करात्करं गोपवधूजनेन करात्करं गोपवधूजनेन करात्करं गोपवधूजनेन नीतस्त्वमातां रसरोजमाला नीतस्त्वमातां रसरोजमाला नीतस्त्वमातां रसरोजमाला व्यालम्बिलोलम्बतुलामलासीः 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 निपाययन्ति स्तनमङ्गकं त्वां निपाययन्ति स्तनमङ्गकं वां
निपाययन्ति स्तनमङ्गकं वा त्वां विलोकयन्ति वदनं हसन्ति विलोकयन्ति वदनं हसन्ति विलोकयन्ति वदनं हसन्ति दशां यशोधा कथमान्न बेजे दशां यशोदा कथमान्न भेजे दशां यशोदा कथमान्न भेजे सधात्रिषः पाहि हरे कथान्मां सतादृशं दृशपाहि हरे गतान्मां सतादृशपाहि हरे गतान्मां श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।